ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः अथ द्वितीयोऽध्यायः। श्रीशुक उवाच इति भागवतपृष्ठः क्षत्रावार्तां प्रियाश्रयां प्रतिवक्तुं न चोत्सेह औत्कण्ठ्यात् स्मारितेश्वरः यपञ्चहायनो मात्रा प्रातराशाय याचितः तन्नै छद्रचयन् यस्य सपर्यां बाललीलया स कथं सेवया तस्य कालेन जरसङ्गतः पृष्टो वार्तां प्रतिब्रूयात् भर्तुपादावनुस्मरन् समुहूर्तमभूतृष्णीं कृष्णाङ्घ्रिसुधया भृशं तीव्रेण भक्तियोगेन निमग्नः साधु निर्वृतः पुलकोद्भिन्न सर्वाङ्गो मुञ्जन्मीलद्यशाशुचः पूर्णार्थो लक्षितस्तेन स्नेहप्रसरसम्प्लुतः शनकैर्भगवल्लोकान्द्र लोकं पुनरागतः विमृज्य नेत्रे विदुरं प्रात्याहोधव उत्समन् उद्धव उवाच कृष्णद्युम्मणिनिर्म्लोचे गीर्णेष्वज्जगरेणः किन्नु न कुशलं ब्रूयां गदग्रीषु गृहेष्वहं दुर्भगो बदलोकोऽयं यदवो नितरामपि ये संवत्सतो न विधु हरिं मीना इवोटुपम् इङ्गितज्ञा पुरुप्रौढा एका रामाश्च सात्वताः सात्वतां वृषभं सर्वे भूदावासममंसन्त देवस्य मायया स्पृष्टा ये चान्यद्दशदाश्रिताः भ्राम्यते धीर्न तद्वाक्यैरात्मन्युत्पात्मनोहरौ प्रदर्श्या तत्पतवसामं वितृप्तदृशां नृणाम् आदायान्तरद्धास्यस्तु स्वबिम्बं लोकलोचनं यन्मर्त्यलीलौपयिकं स्वयोगं मायाबलं दर्शयदा गृहीतं विस्मापनं स्वस्य च सौभगर्धेः परं पदं भूषणभूषणाङ्गं यधर्मः सुनोद्बदराजसूये निरीक्ष्य दृक्स्वस्त्ययनं त्रिलोकः कात्स्येन चाद्येह गतं विधातुरर्वाकृतौ कौशलमित्यमन्यत यय्या यस्यानुरागप्लुतः सरासलीलावलोकप्रतिलब्धमानाः व्रजस्त्रियोद्भृक् दृग्भिरनुप्रवर्त धियो वतस्तु किल कृत्यशेषाः स्वशान्तरूपेष्वितरैः स्वरूपैरभ्यर्ध्यमानेष्वनुकम्बितात्मा परावरेशो महदंशयुक्तो यजोऽपि जातो भगवान् यथाग्निः मां खेदयत्येतदजस्यञ्जन्म विडम्बनं यद्वसुदेवगेः व्रजे च वासो रिभयादिव स्वयं पुरा द्व्यवात्सीद्यदनन्दवीर्यः दुनोति चेदस्मरदो ममैतद्दद्याः पादावभिद्वदन् पित्रोः तादाम्बकं साधुरुशङ्कितानां प्रसीदतं नो कृतनिष्कृतीनां को वा अम्मुष्याङ्घ्रिसरोजरेणुं विस्मूर्तिमीशिदपुमान् विचिक्रन् यो विस्फुरद्भ्रूविटपेन भूमेर्भारं कृतान्तेन तिरश्चकार दृष्टा भवद्भिर्ननुराजसूये चैद्यस्य कृष्णं द्विषतोऽपि सिद्धिः यां योगिनः संस्पृहयन्ति सम्यक् योगेन द्विरहं सहेत तथैव चान्ये नरलोकवीरा य अहाहह वे कृष्णमुखारविन्दं नेत्रे पिबदो नयनाभिरामं भारतास्त्रपूता पदमापुरस्य स्वयं त्वस्यामिदशयस्त्र्यधीशक स्वाराज्यलक्ष्म्याप्तसमस्तकामक बलिं हरद्भिश्चिरलोकपालैः किरीटकोट्येडिदपादपीठः तत्तस्य कैङ्कर्यमलं भृदान्नो विक्लापयत्यङ्गयदुग्रसेनं तिष्ठन्निषण्णं परमेष्टिधिष्ण्ये
न्यबोधयद्देव निधारयेति अहो बगीयं स्तनकालकूटं जिक्कांसयापाय यदप्यसाध्वी लेभे गतिं दातृचितां ततोऽन्यं कं वा दयालुं शरणं व्रजेम मन्ये सुरान् भागवतांस्त्र्यधीशे सा संरम्भमार्गाभिनिविष्टचित्तान् ये संयुगे चक्षदचाक्ष्यपुत्रमंसे सुनाभायुधमापतन्तम् वसुदेवस्य देवक्यां जादो भोजेन्द्रबन्धने चिकीर्षुर्भगवानस्याशमजेनाभियाचितः तदो नन्दव्रजम् इतः पित्रा कंसा द्विबिभ्यताम् एकादश समास्तत्र गुडार्चिसब्बलो वसत् परीतो वत्सपैर्वत्सां चारयन् विह्यरद्विभुः यमुनोपवने कूजद्विजः सङ्गुलितां कृपे कौमारीं दर्शयं चेष्टां प्रेक्षणीयां व्रजौकसां रुन्दन्निवह स्मुग्धबाल सिंहावलोकनः स एव गोधनं लक्ष्म्या निकेतं सिदगोवृषं चारयन्ननुगान् गोपान् रणद्वेणुररीरं मत् प्रयुक्तान् भोजराजेन मायिनः कामरूपिणः लीलया व्यनुदत्तांस्तान् बालक्रीडनकानिव विपन्नान् विषपानेन निग्रह्य भुजगाधिपम् उद्धाप्यापाय तत्तोऽयं प्रकृतिस्थितम् अयाजयत् गोसवेन गोपराजं द्विगुजोतमैः वित्तस्य चोरुभारस्य चिकीर्षन् सद्वयं विभुः वर्षतीन्द्रे व्रजकोपात् भग्नमानेति विह्वलः गोत्रलीलातपत्रेण त्रादो भद्रानुगृह्णता शरश्चक्षिकरैर्मिष्टं मानयन् रजनीमुखं गायन् कलपदं रेमे स्त्रीणां मण्डलमण्डनक इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे द्वितीयोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।